श्री गुरुभ्यो नमः। इदानीं अनुवृत्तिः भवति। आकडाराधिकारस्थ भ पद संज्ञादि विषये तु यथोद्देशपक्षः एव इति तत्रत्य परत्वेन एव बाध्यबाधक भावः। इदानीं कश्चन विशेषः। इतः पूर्वम् अस्माभिः किं दृष्टं, कार्यकालपक्षे संज्ञासूत्राणां तावत् संज्ञासूत्राणां विषये पूर्वत्वं परत्वम् इत्येतादृश निर्णयः कस्य आधारेण भवति इत्युक्ते अष्टाध्यायी पाठ आधारेण न, अपितु यस्य यस्य विधिसूत्रस्य संस्कारार्थम् उपकारार्थं यद्यत् संज्ञासूत्रं तस्य तस्य विधिसूत्रस्य सन्निधिं प्रति आगच्छन्ति तत्तद् विधिसूत्रस्य यदि पूर्वत्वं तर्हि तद् उपकारक संज्ञासूत्रस्यापि पूर्वत्वं, तत्तद् विधिसूत्राणां यदि परत्वं तर्हि तद् उपकारक संज्ञासूत्राणामपि परत्वम् इति एतादृशरीत्या निर्णयः कृतः। एवञ्च संज्ञासूत्राणां पूर्वत्वं परत्वं वा अष्टाध्यायी पाठाधारेण न भवति इति निर्णीतम्। परन्तु अत्र कश्चन अपवादः। कुत्र इत्युक्ते आकडाराधिकारः इति एकः अधिकारः। आकडारादेका संज्ञा इति एकं सूत्रम्। इतः परं तावत् कडाराः कर्मधारये इति एकं सूत्रं तावत् ततः परं पठ्यते। तत्सूत्रपर्यन्तं मध्ये यानि यानि सूत्राणि सन्ति तैः सूत्रैः याः याः संज्ञाः विहिताः ताः संज्ञाः तासां संज्ञानां मध्ये यदि एकस्य एव बहूनां संज्ञानां प्राप्त्यवकाशः अस्ति तथापि एका एव संज्ञा भवति। एकस्य एका एव संज्ञा इत्युक्ते सः अधिकारः आकडाराधिकारः। आकडारादेका संज्ञा इत्यारभ्य कडाराः कर्मधारये इति पर्यन्तं विद्यमान सन्दर्भस्य आकडाराधिकारः। तत्र सूत्रे तत्र अधिकारे तावत् बहूनि सूत्राणि सन्ति। तैः सूत्रैः तत्र बह्व्यः संज्ञाः विधीयन्ते। तत्र तासां संज्ञानां मध्ये एकस्य एव एकाधिकसंज्ञानां यदि प्राप्तिः इत्युक्ते प्रथमसूत्रेणापि काचन संज्ञा भवितुमर्हति, द्वितीयसूत्रेणापि कस्याश्चन संज्ञायाः प्राप्त्यवकाशः विद्यते इत्येवं रीत्या यदि स्यात् तर्हि सर्वाः अपि संज्ञाः भवेयुः वा इति पृष्टे न, एकस्य एका एव संज्ञा भवति। या परा अनवकाशा च इति वदति। तयोः अथवा तासां संज्ञानां मध्ये या संज्ञा तावत् परत्र विद्यते, या संज्ञा तावत् अनवकाशा विद्यते इत्युक्ते यस्याः संज्ञायाः अवकाशः अन्यत्र कुत्रापि नास्ति, परन्तु अत्र एव लक्ष्ये तस्याः संज्ञायाः अवकाशः विद्यते, सा संज्ञा अनवकाशा इति उच्यते। एवञ्च या संज्ञा परा विद्यते अनवकाशा च विद्यते सा एव संज्ञा भवति, एका एव संज्ञा भवति, एकाधिकसंज्ञानां प्राप्तिः नास्ति इति वदति। आकडारात् एका संज्ञा इति वदति। सा च एका संज्ञा परा भवति इति उक्तं, या परत्र विद्यते। अत्र परा इत्युक्ते अष्टाध्यायी पाठकृत परत्वम् आश्रयणीयं वा अथवा इतः पूर्वं यथा वा विचारः कृतः तत्तद् विधिसूत्राणां सन्निधौ विद्यमान तत्तत् संज्ञासूत्राणि आधारीकृत्य तत्तद् विधिसूत्रापेक्षया एव तत्तत् संज्ञासूत्राणामपि परत्वम् इति इतः पूर्वं विचारितं किल, तद्वदेव वा इति प्रश्नः। तदानीं वदति नागेशः, आकडाराधिकारे अयं नियमः नास्ति। कः नियमः? विधिसूत्रापेक्षया एव संज्ञासूत्राणां पूर्वत्वं परत्वम् इति एतादृश नियमः नास्ति, अपितु अष्टाध्यायी पाठे यदि परत्वं तर्हि तादृशपरत्वमेव आकडाराधिकारस्थ भ पद संज्ञादि विषये भसंज्ञा यचिभं पदसंज्ञा स्वादिश्वसर्वनामस्थाने सुप्तिङन्तं पदम्। एवञ्च कस्यचित् भसंज्ञा अपि भवतु पदसंज्ञा अपि भवतु इति पृष्टे तत्र पदसंज्ञायाः प्राप्तिः अपि भवति,
बसंज्ञायाः प्राप्तिः अपि भवति इत्युक्ते न एकस्य एका एव संज्ञा। सा च संज्ञा परा। परा इत्युक्ते तत्र आकडाराधिकारे पाठप्रयुक्तपरत्वमाश्रित्य एव व्यवहारः। आकडाराधिकारस्थ पदसंज्ञादिविषये तु यथोद्देशपक्षः एव। एवञ्च आकडाराधिकारे विद्यमानसूत्राणां विषये कार्यकालपक्षः एव न आश्रयणीयः। इतः पूर्वं मया उक्तं कस्यांचित् कक्ष्यायां यथोद्देशपक्षः तावत् केषांचित् छात्राणां कृते, कार्यकालपक्षः तावत् अन्येषां केषांचित् छात्राणां कृते इति उक्तं। तर्हि तस्य छात्रस्य अपेक्षानुरोधं सर्वेषामपि सूत्राणां पक्षद्वयमपि भवति वा इत्युक्ते न, केवलं शास्त्रनिर्वाहार्थमेव एतादृशपक्षद्वयं, परन्तु तत् पक्षद्वयम् एतादृशछात्राणाम् उपकाराय भवति इति स्पष्टार्थमुक्तं तावदेव। इदानीं किमायातम् आकडाराधिकारे कार्यकालसंज्ञा एव न भवति। यथोद्देशपक्षमाश्रित्य तादृशपाठस्य प्रामुख्यं विद्यते। एवञ्च यत् यत् संज्ञासूत्रं यस्मिन् क्रमे पठ्यते इति सः क्रमः छात्रेण, केन छात्रेण, यः तावत् तदनन्तरं पश्यामि इति चिन्तयति तादृशोऽपि छात्रः अत्रैव प्रकरणे संज्ञासूत्राणि पठित्वा तेषां क्रममपि सः जानीयात्। तत्र यथोद्देशपक्षः एव इति तत्रत्य परत्वेनैव बाध्यबाधकभावः। तत्र एकं सूत्रं बाध्यं भवति, अन्यत् सूत्रं बाधकं भवति। इदानीं तत्र आकडाराधिकारे पूर्वसूत्रं विद्यते, आकडाराधिकारे एव परम् अपि एकं सूत्रं विद्यते। एकस्य लक्ष्यस्य तावत् पूर्वशास्त्रेण अपि संज्ञा प्रसक्ता, परशास्त्रेण अपि संज्ञा प्रसक्ता। तदानीं परमेव बलवती इति उक्तं, या परा अनवकाशा च। एवञ्च परं तावत् बाधकं भवति, पूर्वं तावत् बाध्यं भवति। उभयोर्मध्ये बाध्यबाधकभावः कस्य आधारेण इत्युक्ते तत्र पाठकृतपरत्व आधारेण एव। तदनन्तरं पदादिसंज्ञानां तत्र जातशक्तिग्रहेणेव त्रिपाद्यामपि व्यवहारः। अन्यः प्रश्नः, ओ एवं वा, तर्हि आकडाराधिकारे सुप्तिङन्तं पदम् इति पदसंज्ञाविधायकम् एकं सूत्रं विद्यते। स्वादिष्वसर्वनामस्थाने इति तदपि पदसंज्ञाविधायकं सूत्रं। यथोद्देशपक्षः एव इति भवता उक्तं किल, पदसंज्ञासूत्रविषये यथोद्देशपक्षः एव। तर्हि यथोद्देशपक्षः एव यदि आश्रियते तर्हि परशास्त्रे त्रिपाद्यां पाणिनिना पदस्य, पदात् इत्येवम् एकं पदं प्रयुज्यते। तत्र पदं नाम किम् इति कस्यचित् शिष्यस्य आकाङ्क्षा विद्यते। कस्य? तत्र कार्यकालपक्ष तत्र आश्रित्य यः शिष्यः पठति तस्य, सर् पदं नाम किं, भोः पदं नाम किम् इति कुत्र पृच्छति सः? त्रिपाद्यां पृच्छति। तर्हि तदर्थं तस्य शिष्यस्य उपकारार्थं एतत् सूत्रद्वयं, सुप्तिङन्तं पदं वा भवतु, स्वादिष्वसर्वनामस्थाने वा एतत् सूत्रं वा भवतु, एतद्वयमपि तत्र गच्छेद्वा न वा इति पृच्छति। तदानीं वदति, न, सोऽपि शिष्यः किं कुर्यात्, स्वादिष्वसर्वनामस्थाने यचिभं तद्वत् सुप्तिङन्तं पदम् इत्यादि सूत्राणि अत्रैव पठेत्। यद्यपि सः कार्यकालपक्षाश्रयी शिष्यः भवेत् तथापि अत्रैव पठित्वा अत्र एव तस्य शक्तिग्रहः स्यात्। इत्युक्ते पदम् इति एकः शब्दः। पदम् इति शब्दस्य कुत्र शक्तिः विद्यते? सुबन्ते तिङन्ते च समुदाये सम्बन्धः विद्यते। एवञ्च सुबन्त तिङन्त समुदायाः पदम् इति एकः शब्दः, उभयोर्मध्ये सम्बन्धः शक्तिः विद्यते इति शक्तिग्रहः तस्य तादृशस्यापि शिष्यस्य कुत्र भवेत्? तत्र आकडाराधिकारे एव भवेत्। तत्र यः शक्तिग्रहः, शक्तिज्ञानं तस्य जातं, तेन शक्तिज्ञानेन अन्यत्र सर्वत्र सः व्यवहर्तुं शक्नोति। परन्तु अत्र यथोद्देशपक्षः एव। पदादिसंज्ञानां तत्र जातशक्तिग्रहेण एव त्रिपाद्यामपि व्यवहारः। एवञ्च कार्यकालपक्षे, कार्यकालपक्ष आश्रयणे अपि त्रिपाद्यां विद्यमान विधिसूत्राणि उपकर्तुम् आकडाराधिकारस्थ संज्ञासूत्राणि
तत्र न गच्छेयुः। यथा वा अदसोमात् इति एतत् सूत्रं स्वस्य स्थानं त्यक्त्वा कार्यकालपक्षम् आश्रित्य तत्र त्रिपाद्यां विद्यमानं किं सूत्रम् अणोप्रगृह्यस्य अनुनासिकः इति सूत्रं प्रति तत्र गतवत् इति अस्माभिः दृष्टं, तथा एतेषां विषये नास्ति। अतएव पूर्वत्रासिद्धम् इति सूत्रे भाष्ये परिभाषाणामेव त्रिपाद्याम् अप्रवृत्तिम् आशंक्य कार्यकालपक्षाश्रयणेन समाहितम् इत्याहुः। एतद् उपोद्बलकतया एतावत्पर्यन्तं नागेशभट्टेन यदुक्तं तस्य प्रामाणिकत्वं स्यात् किल। नागेशः स्वेच्छया वदति इति कश्चन न ब्रूयात्। अतः भाष्यकारः अपि एवमेव अभिप्रैति इति भाष्यकारस्य सन्दर्भं तावत् उदाहरति। भाष्यकारः अदसोमात् पूर्वत्रासिद्धम् इति सूत्रे कञ्चन विचारं करोति। कीदृशविचारः इत्युक्ते पूर्वस्मिन् शास्त्रे कर्तव्ये परं शास्त्रम् असिद्धम् इति अनेन सूत्रेण पूर्वत्रासिद्धम् इति सूत्रेण उच्यते। तर्हि पूर्वशास्त्रसन्निधौ परशास्त्रम् असिद्धं भवति। पूर्वशास्त्रे एव बहूनि परिभाषासूत्राणि सन्ति। तर्हि सर्वाण्यपि परिभाषासूत्राणि पूर्वशास्त्राणि। तर्हि तेषां सन्निधौ परशास्त्रं सर्वम् असिद्धं भवति। परशास्त्रे यदि सप्तमी उदाहरणार्थं तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषासूत्रं स्वीकुर्मः, तत्सूत्रं पूर्वं विद्यते, पूर्वशास्त्रं विद्यते। परशास्त्रे यदि सप्तमी निर्देशः, तत्र सप्तम्याः कः अर्थः इति बोद्धुं तस्मिन् इति निर्दिष्टे पूर्वस्य इति पूर्वशास्त्रेण उपकारः नैव कर्तुं, नियमः नैव कर्तुं शक्यते। किं कारणं? तत्सूत्रं पूर्वशास्त्रं विद्यते, तस्मिन् इति निर्दिष्टे पूर्वस्य इति तत्सन्निधौ एतद् असिद्धं भवेत् किल। किं कर्तव्यं? पूर्वत्रासिद्धम् इति यदि सर्वथा नियमः आश्रियते तर्हि पूर्वशास्त्रे विद्यमानपरिभाषासूत्रैः, तत्रैव विशेषः, पूर्वशास्त्रे विद्यमानपरिभाषासूत्रैः परशास्त्रे उपकारः कदापि न चलति इति पृच्छति। तदानीं स एव भाष्यकारः चिन्ता मास्तु, अस्माकं हस्ते कार्यकालपक्षः इति एकः उपायः अस्ति। यद्यपि पूर्वत्रासिद्धम् इति उक्तं तथापि कार्यकालपक्षः इदानीं यथा वा ई-पास् इति एकं विद्यते, तदाश्रित्य सर्वत्र व्यवहारं कर्तुं वयं शक्नुमः इति स्थितिः विद्यते। सर्वोपि यत्र कुत्रापि गन्तुं न शक्नोति इति सामान्य विधिः, सामान्य निषेधः विद्यते। तदनन्तरम् ई-पास् आधारेण सर्वत्र गन्तुं शक्नोति इति यथा वा अस्माकं रिलैक्सेशन् विद्यते, तद्वदेव पूर्वत्रासिद्धम् इति नियमे कृतेपि कार्यकालपक्षमाश्रित्य परिभाषासूत्राणि त्रिपादीं प्रति गन्तुं शक्नुवन्ति इति वदति। अत्र नागेशः पृच्छति, पश्यतु भाष्यकारः परिभाषासूत्राणि त्रिपादीं प्रति आगन्तुं न शक्नुवन्ति किल इत्येव प्रश्नं कृत्वा तस्य समाधानम् उक्तवान् कार्यकालपक्षाश्रयणेन इति। संज्ञासूत्राणि तत्र यथा वा परिभाषासूत्राणि तद्वत् संज्ञासूत्राणि अपि सन्ति। तर्हि संज्ञासूत्राणां विषयेपि सः स्वस्य अभिप्रायं तावत् आविष्कृतवान् स्यात् भाष्यकारः। किमिति? संज्ञासूत्राणि अपि पूर्वत्रासिद्धमिति नियमे कृते संज्ञासूत्राणि अपि परशास्त्रं प्रति आगन्तुं न शक्नुवन्ति इत्यपि सः आशंकां प्रकटीकृतवान् स्यात् किल। परन्तु तथा न कृतवान्। परिभाषाणां विषये एव किं कृतवान्? आक्षेपं कृत्वा कार्यकालपक्ष आश्रयणेन समाधानमपि उक्तवान्। एवञ्च किं जातं? कार्यकालपक्षाश्रयणेन सर्वाण्यपि परिभाषासूत्राणि एव सदा परशास्त्रं प्रति आगच्छन्ति, सर्वाण्यपि संज्ञासूत्राणि परशास्त्रं प्रति आगच्छन्ति इति नियमः नास्ति। किं कारणं? संज्ञासूत्राणां बहुविधानां संज्ञासूत्राणां मध्ये आकराराधिकारस्थ संज्ञासूत्राणां कदापि परशास्त्रे प्रवेशः नास्ति इति सूचनार्थमेव परिभाषा विषये एव आशंकां समाधानं च कृतवान् इति वदति नागेशः। अतएव पूर्वत्रासिद्धम् इति सूत्रे भाष्ये परिभाषाणाम् एव त्रिपाद्याम् अप्रवृत्तिम् आशंक्य कार्यकालपक्ष आश्रयणेन समाहितम् इत्याहुः। इत्याहुः नाम केचित् इति आरब्धं किल, तत्र अन्वयः केचित्तु इति आरब्धम्, इत्याहुः इति पर्यन्तं तस्य अन्वयः। यथोद्देशपक्षः प्रगृह्य संज्ञा प्रकरणे भाष्ये एतावत् पर्यन्तं
यथोद्देशपक्षः विवृतः कुत्र अस्ति इत्युक्ते प्रगृह्यसंज्ञाप्रकरणे भाष्ये एते विचाराः सन्ति इति सामान्यतया उक्तम्। तत्र एतावत्पर्यन्तं मध्ये मध्ये कार्यकालपक्षोऽपि व्याख्यातः एव, तथापि कार्यकालपक्षः विशिष्य व्याख्यातव्यः इति मनसि निधाय इतः परं तावत् कार्यकालपक्षं व्याख्यातुम् आरभते। कार्यकालम् इत्यस्य च कार्येन काल्यते स्वसन्निधिं प्राप्यते इत्यर्थः। एतत् मया प्रथमकक्ष्यायामेव एतस्याः परिभाषायाः प्रथमपाठनवेलायामेव मया उक्तं। कार्यकालम् इदानीं कार्यकालं संज्ञापरिभाषम् इति विद्यते। संज्ञापरिभाषम् इति समाहारद्वन्द्वः, संज्ञा च परिभाषा च तयोः समाहारः इति। अस्माकं मनसि यदि सः अर्थः स्फुटं न प्रतीयते तर्हि समाहारद्वन्द्वः मास्तु, इतरेतरयोगद्वन्द्वमेव आश्रित्य वयं तावत् विचारं कर्तुं शक्नुमः। संज्ञा च परिभाषा च संज्ञापरिभाषे, तर्हि कार्यकाले इति वयं तथा पठामः। कार्यकाले संज्ञापरिभाषे यदि एतदपि न स्फुटं प्रतीयते तर्हि पृथक् पृथक् वाक्यद्वयं कुर्मः। कार्यकाला संज्ञा, कार्यकाला परिभाषा इति एवम्। अथवा सूत्रशब्दयोजनं यदि कर्तव्यं तर्हि कार्यकालं संज्ञासूत्रं, कार्यकालं परिभाषासूत्रम् इति स्वीकुर्मः। कः अर्थः? संज्ञासूत्रं तावत् कार्यकालम् अस्ति, तद्वत् परिभाषासूत्रमपि कार्यं कालम् अस्ति। कार्यकालं नाम किं? कार्येन काल्यते, काल्यते नाम आकृष्यते, कलचेष्टायाम् इति धातुः, अतः काल्यते नाम आकृष्यते। केन? विधिसूत्रेण। विधिसूत्रेण यत् सूत्रं काल्यते तत्सूत्रं कार्यशब्देन विधिसूत्रम् अथवा विधिः स्वीकर्तव्यः। कार्येण विधिना अथवा विधिसूत्रेण काल्यते यत् आकृष्यते तत् कार्यकालं। विधिसूत्रं किम् आकर्षति इत्युक्ते विधिसूत्रं तावत् संज्ञासूत्रमेव कर्षति, आकर्षति। तत्र परिभाषासूत्रमेव स्वसन्निधिं प्रति कर्षति, आकर्षति। एवञ्च संज्ञासूत्रं कथमस्ति? कार्यकालम् अस्ति, परिभाषासूत्रमपि कार्यकालम् अस्ति। एतदेव संक्षिप्य कार्यकालं संज्ञापरिभाषम्। किमर्थं कार्यं? कार्यं नाम विधिः, कार्यसूत्रं नाम वाक्यं, तावानेव भेदः। तत्र विधिसूत्रम् इत्युक्ते वाक्यं स्वीकर्तव्यं, विधि इत्युक्ते तत्र यत् विधेयं विद्यते अथवा यत् विधानं विद्यते तादृश अर्थः स्वीकर्तव्यः, तावदेव। कार्येण इत्युक्ते विधिना, विधिसूत्रेण स्वसंस्काराय, स्व इति विधिसूत्रसंस्काराय स्ववृत्तिलिङ्गचिह्नितपरिभाषाणाम् आक्षेपः भवति। एकम् उदाहरणम् उक्त्वा परिसमापयामि। कार्यं किम्? किं कार्यम्? इको यणचि इति कार्यं। कार्यं नाम विधिसूत्रं। तत्र किं विद्यते? अचि इति सप्तमी विद्यते। एवञ्च सप्तमी विभक्ति सहितं पदम् अचि इति, तादृश अचि इति सप्तमी विभक्ति सहित पद सहितं विद्यते इको यणचि इति पदम्। एवञ्च तत्सूत्रं विद्यते। किं करोति? स्ववृत्ति इत्युक्ते इको यणचि इति सूत्रवृत्ति लिङ्ग, किं लिङ्गमस्ति? सप्तमी विभक्तिरूपं लिङ्गमस्ति। तादृशलिङ्गेन चिह्नितम् एतादृश सप्तमीम् अधिकृत्य कुत्र उक्तं? तस्मिन् इति निर्दिष्टे पूर्वसे इति सूत्रे उक्तं विद्यते। एवञ्च स्ववृत्ति विधिसूत्रवृत्ति लिङ्ग चिह्निता या परिभाषा विद्यते, चिह्निताः याः परिभाषाः सन्ति तासां परिभाषाणाम् आक्षेपः, तासां परिभाषाणाम् आक्षेपं कुर्वन्ति एतानि विधिसूत्राणि। ताः परिभाषाः आक्षिप्यन्ते, काल्यन्ते इति यावत् इति सम्पूर्णः पिण्डितः अर्थः। कार्येण स्वसंस्काराय स्ववृत्तिलिङ्गचिह्नितपरिभाषाणाम् आक्षेपः इति यावत्। एतावता समापयामः। श्रीगुरुभ्यो नमः।